व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयात्तनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य सप्तमाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य तावत् अष्टाभ्य औष इति सूत्रस्य अनन्तरं स्वमूर्नपुंसकात् इति सूत्रस्य च व्याख्यानं भविष्यति। अष्टाभ्य औष इति सूत्रविषये तावत् काशिकाकारः कथयति, अष्टाभ्य इति कृताकारः अष्टन शब्दः गृह्यते। अर्थात यद्यपि अष्टभ्यः औष इति वक्तव्यमासीत् इति अष्टन इति शब्दः वर्तते, किन्तु अत्र यः आत्मसहितः निर्देशः वर्तते तेन ज्ञायते अत्र औष इति आदेशः तत्रैव भवति यत्र अष्टन शब्दात् अष्टन आविभक्तो इति सूत्रेण आत्मविधानं भवति। अतएव अत्र काशिकाकारः वदति, अष्टाभ्य इति कृताकारः कृतः आकारः आदेशः यस्मिन् एवं भूतः यः अष्टन शब्दः सः औष विषये गृह्यते। तेन कृताकारात् अष्टन शब्दात् विहितः यः जस् विभक्तिः शस् विभक्तिः तस्य स्थाने औष इति आदेशं विदधाति। अतएव अत्र तस्मात् उत्तरस्य जस्सो औष इति अयम् आदेशः भवति। अष्टौ तिष्ठन्ति, अष्टौ पश्य, अष्टौ तिष्ठन्ति इति अष्टौ इति शब्दः प्रथमा बहुवचनान्तः, अष्टौ पश्य इति अष्टौ शब्दः द्वितीया बहुवचनान्तः। अत्र अष्टम शब्दः नित्यं बहुवचनान्तः इति सर्वे जानन्त्येव। कृताकारस्य ग्रहणं किम्? अर्थात यस्मिन् अष्टन शब्दे आत्मविधानं जातं तत्रैव अष्टाभ्य औष इति सूत्रेण अष्टन शब्दात् विहितयोः जस्सोः अत्र औष इति आदेशः करोति। तत्र कृताकारस्यैव अष्टन शब्दस्य ग्रहणम् इति कथनस्य किं फलं किं प्रयोजनं वा वर्तते? तत्र उच्यते अष्टतिष्ठन्ति, अत्र न भवेत्। अत्र अष्टन इति शब्दात् विहितस्य जसः स्थाने अत्र आत्वं नैव जातः वर्तते। क्षम्यतां, तत्र अष्टन तत्र जसि परे अत्र अष्टन शब्दे अत्र आत्मविधानं नास्ति इति कृत्वा ततः विहितस्य जस् शब्दस्य स्थाने औष इति आदेशः भवति। एवमेव अष्टपश्यत्यापि बोध्यम्। एतदेव कृतात्वस्य ग्रहणं ज्ञापकम्। एतदेव न एतत्सूत्रमेव कृतात्वस्य ग्रहणं ज्ञापकं, यत् कृतात्वस्य अष्टन शब्दस्य ग्रहणं भवति। अत्र एतदेव कृतात्वस्य ग्रहणं ज्ञापकम् अष्टन अभिभक्तो इति आत्मविकल्पस्य ज्ञापकं वर्तते। यद्यपि अष्टन अविभक्तो इति सूत्रे न तु बहुलग्रहणं वर्तते, न तु अन्यतरस्यां, न तु वा केषाञ्चिदपि विकल्पबोधकशब्दानां ग्रहणं नास्ति, न च अनुवृत्तिः। तथा विकल्पविधानं यत् अनेन सूत्रेण क्रियते तत्रापि अष्टाभ्यौष इति अष्ट इति शब्दे यः आत्मनिर्देशः तेन ज्ञायते यत् अष्टन अविभक्ति सूत्रं
विकल्पेन आत्मविधानम अष्टन शब्दात् विदधाति विभक्तौ परे। अग्रे ताव सूत्रम यद् वर्तते तस्य विषये तत्र अत्रापि किञ्चित् चिन्तनं वर्तते। षड्भ्यो लुक् इत्यस्य अयम् अपवादः। अयं नाम अष्टाभ्य औषधि सूत्रम्। यद्यपि अष्टनि शब्दः नान्तः वर्तते, षणान्ता षट् इति सूत्रेण तस्य षट् संज्ञा वर्तते। फलतः तस्मात् विहितस्य जहसः स्थाने षड्भ्योलिति लुकि सति अत्र अष्ट अष्ट एवं रूपेण प्रयोगः भवति। किन्तु अष्टाभ्यो इति सूत्रं षड्भ्यो लुक् इति सूत्रम् अवादत्वात् प्रबाध्य जसशोः स्थाने अत्र औष इति आदेशं विदधाति। कथम अत्र अयम् अपवादः भवति? उच्यते न प्राप्ते इति न्यायेन। ये न प्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति। अत्र अष्टाभ्य औष इत्यस्य अवश्य प्राप्तौ षड्भ्यो इति सूत्रं तस्य बाधकं भवति। अस्मात् हेतोः षड्भ्यो इत्यस्य अत्र अष्टाभ्योषिति अबाधत्वेन प्रवर्तते। यस्तु सुपो धातु प्रातिपदिकयोः इति तस्मिन् प्राप्ते च प्राप्ते चेति स न बाध्यते अष्टपुत्रः अष्टभार्या इति। कश्चन कथितः आसीत् अत्र अष्टन् इति शब्दात् यः विहितः तत्र प्रत्ययः वर्तते सुप्रत्ययः तस्य प्रातिपदिकत्वेन विहितत्वात् प्रातिकावयवत्वान् तस्य लोपः स्यात्। तत्र उच्यते तस्मिन् प्राप्ते च प्राप्ते इति स न बाध्यते अष्टपुत्रः अष्टन् पुत्रः। अत्रापि न बाध्यते। अष्टौ पुत्राः यस्य, अष्टौ भार्याः यस्य अथवा अष्टपुत्राः यस्य अष्टभार्याः अस्य। अत्रापि यद्यपि जस्य विभक्तिः भवति प्रातिपदिक संज्ञा अत्र जायते। अष्टन् जस् पुत्र जस् अष्टन् जस् भार्या जस् इत्यवस्थायाम्। अत्र सुपो धातु प्रातिपदिको इत्यस्य प्राप्तिर्वर्तते। अष्टाभ्य औष इत्यस्यापि तत्र षड्भ्यो इत्यस्य प्राप्तिः वर्तते। तो तस्मिन् प्राप्ते अप्राप्ते च स न बाध्यते। अत्र यस्तु सुपो धातु प्रतीके इति तस्मिन् प्राप्ते च प्राप्ते इति स न बाध्यते अष्टपुत्रः अष्टौ भार्याः। अर्थात् सुपो धातु प्रातिपदिकोः इति सूत्रस्य प्राप्ते अप्राप्ते च अष्टाभ्यो सूत्रं बाधकं न भवति। उच्यते तत्र तदन्त ग्रहणम् अत्र इष्यते। अष्टाभ्यो से तदन्त ग्रहणम् अपि इष्यते। तर्हि अत्र एकः विचारः आयाति। अत्र अष्टजस् पुत्रजस् अष्टजस् भार्याजस् इत्यवस्थायाम् अत्र अष्टान् आविभक्ति सूत्रेण तत्र आत्वं स्यात्। अनन्तरम् अष्टाभ्य औस् इति सूत्रेण औष् इति आदेशः स्यात्। जस् इति परे अस्त्येव सुपो धातु प्रातिपदिक इत्यस्य बाधकः स्यात् इति कश्चन तर्कः अत्र भवति। तदा उच्यते अत्र अष्टाभ्युष्यस्य प्राप्ते अप्राप्ते च स न बाध्यते। अर्थात् सुपो धातु प्रातिपदिक इत्यस्य बाधा न भवति। अपि सुपो धातु प्रातिपदिक इत्यनेनैव सुलोपः भवति इत्यर्थः। अतएव अत्र कथं भवति? तत्र कारणं भवति एका परिभाषा वर्तते। अंतरंगान विधीन बहिरंगो लुग् बाधते। अनया रीत्या अत्र लुग् विधानं यत् सुपो धातु प्रातिपदिके भवति तत् अंतरंगम अपि औष विधिं प्रबाध्य अत्र लुक् प्रवर्तते। तेन अत्र वाक्यावस्थायां प्राप्तः अपि औष न क्रियते। अथवा चेत् औष क्रियते तथापि स्थानगत भावात् तस्य लुग् भवति इति तात्पर्यम् पद्मञ्जरीकारः बोधितवान् एतस्य विषये। अत्र अग्रे तत्र काशिकाकारः कथयति
यत अष्टाभ्य औष इत्यत्र कृतकारात् अष्टन शब्दात् विभक्तौ पर जसशोः अत्र औष इति आदेशः भवति तत्र अष्टन इति शब्दे तदन्त ग्रहणमिति कर्तव्यम् अष्टन शब्दात् अष्टन शब्दान्तात् विहितस्य जसशोः विहितयोः जसशोः अत्र औष इति आदेशः भवति तेन किं जायते परमास्य ते अष्ट या परमा उत्तमास्य ते अष्ट इति विग्रहे अत्र समासाधिकारे सति परमाष्टन उत्तमाष्टन इति शब्दात् यदा जस् विभक्तिः भवति शस् विभक्तिः भवति तत्रापि अष्टाभ्य औषिति सूत्रेण तत्र औषिति आदेशे तत्र वृद्धाधिकारे सति परमाष्टौ उत्तमाष्टौ इति प्रयोगो भवतः प्रियाष्टानः इत्यात्वस्य इत्यत्र आत्वस्य अभावात् औस्त्वं न भवति प्रियाष्टानः प्रियाः अष्ट यस्य सः प्रियाष्टन इति शब्दः भवति तेन प्रियाष्टा प्रियाष्टानो प्रियाष्टानः इति भवति अत्र यः आत्वं वर्तते सः अत्र आत्वं नैव विहितः वर्तते अष्टनाभियुक्तो इति सूत्रेण अपितु अत्र सर्वनामस्थाने जहाँ सम्बुद्धो इति सूत्रेण अत्र दीर्घः कृतः वर्तते इति कृत्वा अत्र प्रियाष्टानः इति प्रियाष्टन शब्दात् जस् विभक्तौ अत्र आत्वाभावात् प्रियाष्टन जस् प्रियाष्टन शस् इत्यत्र आत्वाभावात् औष इत्यस्य आदेशप्रवृत्तिर्न भवति इत्यर्थः एवं रूपेण अतीव शोभनं चिन्तनं वर्तते तावत् भाष्यकारस्य अधुना वयं चिन्तयामः भाष्यदृष्ट्या भाष्यकारः एतद् विषये किं वदति भाष्यकारः कथयति औषघौ औषघौ इति वक्तव्यम् अत्र प्रश्नः भवति किम् इदम् अघौ इति औष भवति किन्तु अघौ इति वक्तव्यम् अर्थात तत्र घी विषये न भवति किमिदम् अघौ इति प्रश्नः उच्यते अनुत्तरपदे अर्थात उत्तरपदे परे न भवति अघौ इत्यस्य तात्पर्यं भवति उत्तरपदे अनुत्तरपदे अर्थात उत्तरपदे परे न भवति इत्यर्थः अघौ इत्यस्य तात्पर्यं भवति किमिदम् अघौ इति अनुत्तरपदे इति अर्थात अनुत्तरपदे भवेत् यदा अर्थात अविद्यमानम् उत्तरपदं यस्मात् तथा भूतः यदा अत्र अष्टन शब्दः भवति अतएव अनुत्तरपदे इत्युक्तम् अनुत्तरपदे विद्यमानात् अष्टन शब्दात् विहितस्य जसः शसः औष इति भवति इति तात्पर्यम् अनेन ज्ञायते प्रश्नः भवति एतत् कथनस्य प्रयोजनं किं विद्यते तदा उच्यते इहमाभूत् अष्टपुत्रः अष्टभार्यः अष्टपुत्राः अस्य अष्टभार्याः यस्य इति अत्र बहुव्रीहि समासः अत्रापि अष्टन शब्दात् जस् विभक्तिः वर्तते उभयत्र अतः अत्रापि आत्वं स्यात् अनन्तरम् औष इति आदेशः स्यात् किन्तु यदा औषघौ इति क्रियते तदा उत्तरपदे परे अष्टम शब्द सत्वात् तस्मात् विहितस्य जशः स्थाने अत्र औष इति आदेशः न भवति तत्र प्रश्नः भवति भवतु नाम औष इति आदेशः तस्यापि लुग् भविष्यति सुबोधादि प्रातिपदिक इति सूत्रेण तर्हि अत्र
औषधौ इति कथनस्य तु आवश्यकता एव नास्ति। अस्तु लुक् तत्र उच्यते अस्त्वत्र औस्त्वं लुक् भविष्यति, अर्थात औष सत्यपि अत्र लुक् भविष्यति, तत्रापि न काचन हानिः। तदा अत्र उच्यते अष्टभ्यो इत्येव प्रसज्यते। यदा लुक एव करणीयमासीत् तर्हि षड्भ्यो लुक् इत्यनेनैव लुक् स्यात्। षड्भ्योऽप्येवं प्रसज्यते अर्थात् लुक् भवितुमर्हति। तर्हि इहापि तर्हि प्राप्नोति, अष्टौ तिष्ठन्ति, अष्टौ पश्य, अत्रापि षड्भ्यो लिखिति लुक् स्यात्। यदा तत्रोच्यते अत्रापि तथा भवितुमर्हति। तदा उच्यते तत्र तु न भवितुमर्हति। कथमिति अपवादः, अर्थात अष्टाभ्य औष इति सूत्रं षड्भ्यो लिखित सूत्रस्य अपवादः भवति। अबाधत्वात् तत्र औस्त्वं लुकं बाधिष्यते, अर्थात अत्र औस्त्वं भवति अपवादः। तेन अबाधत्वात् षड्भ्यो प्राप्तः यः लुक तं बाधिष्यते। तत्र प्रश्नः भवति इहापि तर्हि बाधेत अष्टपुत्रः अष्टभार्यः। तदा उच्यते अत्र तु बाधकः न भवितुमर्हति। कथमिति यस्य विषये, यस्य लुकः विषये औस्त्वं तस्यापवादः। यस्य लुकः विषये औस्त्वं प्राप्नोति तस्य लुकः अबाधः भवति, अन्यस्य बाधः न भवति। अष्टान जस अष्टान शस् इत्यवस्थायाम् अत्र षड्भ्यो लुक् इति लुकपि प्राप्नोति, औषित्ये प्राप्नोति। तर्हि निरवकाशो विधिरवबाधः इति कृत्वा अत्र अष्टाभ्य औषित्ये निरवकाशः भवति। तेन षड्भ्यो लिखित सूत्रं बाधते। अथ च यः अन्यः वर्तते तस्य लुक् बाधकः न भवति। यस्य लुकः विषये औस्त्वं तस्य अपवादः। किन्तु अत्र यो वा तस्मात् अनन्तरः अथवा अनन्तरस्य लुकः बाधकं भवति, अर्थात अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। तेन अत्र अनन्तरः कः भवति, अनन्तरः भवति अत्र षड्भ्यो लिखितं तस्यैव बाधकः भवति अष्टाभ्य औषिति, अन्यस्य बाधकः न भवति इत्यर्थः। प्रश्नः भवति कुत एतत्, भवता एतत् कथं वर्तते। तदा तथैव सा परिभाषा भाष्यकारेण कथिता, अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। तत्र पुनः प्रश्नः जायते अथ ये कस्मान्न भवति औस्त्वम् अष्ट तिष्ठन्ति अष्ट पश्य, अत्रापि औस्त्वं भवेन्न। तदा उच्यते यत्र आत्वं कृतं वर्ते तत्रैव विहित अष्टन शब्दात् विहितयोः जश्रशोः औष इत्यादेशः भवति। आत्वं यत्र तत्र औस्त्वम् इति वार्तिककारः वदति। यत्रैव आत्वं तत्रैव औस्त्वेन भवितव्यम्। यत्र आत्वं वर्तते तत्रैव औष भवति, यत्र आत्वं नास्ति तत्र औष आदेशोऽपि नास्ति। कुत एतत्, कथमित्थं क्रियते। तथा हि अस्य ग्रहः कृतः, तथा हि एवं रूपेण अस्य अष्टाभ्य औषितूर्स्य ग्रहः ज्ञानं कृतः वर्तते। तथा हि अस्य आत्मभूतस्य ग्रहणं क्रियते। कथम् आत्मस्य ग्रहणं ज्ञानं वा क्रियते। अष्टाभ्य इति निर्देशस्तत्र शब्दात् अष्टाभ्य औष सूत्र अष्टाभ्यः इत्युक्तं वर्तते। तेन अत्र इत्थम् उच्यते। तदा एवम् उच्यते अयि भो ननु च नित्यम् आत्मम्, आत्मं तु सर्वदैव सेवितम्। अष्टानाविभक्तोपरि आत्मं भवति, न तस्य अनित्यत्वं। तर्हि सर्वत्र अष्टाभ्य औषित्येव स्यात्। तत्र अष्टाभ्य सूत्रस्य प्रवृत्तिः सर्वत्रैव स्यात्। किमर्थम् अत्र विषये वयं तथा उक्तं वर्तते। ननु च नित्यमात्मम्। तदा भाष्यकारः एतदेव अर्थात अष्टाभ्य औषित निर्देशः एव ज्ञापयति यत् अत्र अष्टाभ्य औषित यत् आत्मं भवति तद्वैकल्पिकम्। विभाषा आत्मम् इति यदयम् आत्मभूतस्य ग्रहणं करोति अष्टाभ्य औषित इत्यर्थः हि अष्टनित्ये ब्रूयात् चेत् एवं न स्यात्।
तर्हि अष्टनः औष इति स्यात्। कथम् अष्टाभ्यः औषितित्वं वर्तते? एतस्य विचारितस्य विषयस्य तत्र ग्रहणार्थम् अत्र कारिकाद्वयं भाष्यकारेण उपन्यस्तम्। औषाघवस्तु लुक् तत्र षड्भ्योऽप्येवं प्रसज्यते अवादो यस्य विषये यो वा तस्मादनन्तरः आत्रं यत्र तु तत्रौस्त्वं तथा ह्यस्य ग्रहकृतः स्वमोर्लुक्षत्यदादीनां कृते ह्यत्वेन लुग् भवेत्। तात्पर्यं किमस्ति? यत्र औष आदेशः अष्टाभ्युत सूत्रेण यद्भवति तद्विषये अगौ इति अर्थात् अनुत्तरपदे औष इत्यस्य औष इति आदेशः भवति। अत्र अष्टन शब्दात् कृताकारात् अष्टन शब्दात् विहितस्य जशसोः औष इति भवति। अनुत्तरपदे अर्थात् उत्तरपदे परे न भवति इत्यर्थः। लुक् तत्र षड्भ्योऽप्येवं प्रसज्यते। यद्यपि एतस्याम् अवस्थायां षड्भ्यो सूत्रेण लुकः अविप्रसक्तिर्भवति, किन्तु अपवादः यस्य विषये अत्र अयं बाधकः षड्भ्यो लुक् इति सः विषयः अष्टाभ्यो उषि इति औषविधानरूपः षड्भ्यो लुक् इति सूत्रम् अबाधत्वात् बाधकः। यो वा तस्मात् अनन्तरः तर्हि अन्यस्यापि बाधकः स्यात् उच्यते। अन्यस्य बाधकः न भवति। यो वा तस्मात् अनन्तरः, तस्मात् यः अनन्तरः अव्यवहितः पश्चात् वर्तस्य बाधकः स्यात्, न तु सर्वस्य परस्य। अनन्तरस्य विधिर्वा भवति प्रतिषेधः इति नियमस्य सत्त्वात्। आत्मं यत्र तु तत्रौस्त्वं, यत्र आत्ममष्टन शब्दात् विहितं तत्रैव तथा भूतस्य तत्र कृतात्वस्य अष्टाशब्दात् विहितस्य जस्सशोः औष इति आदेशः भवति। तथा ही अस्य ग्रहः कृतः। यतो तथैव अस्य ग्रहणानि ज्ञानं कृतः वर्तते, ग्रहणं क्रियते। तथा भूतस्य कृतात्वस्यैव अष्टन शब्दात् अष्टाशब्दात् विहितस्य जस्सशोः विधानार्थं ग्रहणं क्रियते। स्वमोर्लुक्त्यदादीनां कृते हि अत्वे न लुक् भवेत्। स्वमोर्लुक् इति सूत्रं त्यदादीनां कृते अपवादः भवति। तेन तत्र पूर्वं लुग् भवति प्रत्ययस्य, अतएव तदादीनाम इति सूत्रेण आत्मं पश्चात् भवति। तो तदादीनामः इति सूत्रं प्रवाद्य समोर्नपुंसकात् इति पूर्वं लुग् भवति। यतोहि अत्वे कृते लुक् न भवितुमर्हति। एवं रूपेण अत्र एतस्य विचारः सूत्रस्य एतस्मिन् तत्र भाष्यग्रन्थे कृतो वर्तते। अधुना वयं समोर्नपुंसकात् इति सूत्रविषये विचारं कुर्मः। स्वमोर्नपुंसकात् इति यत् सूत्रं वर्तते सः कथयति, भाष्यकारः एतस्य व्याख्यानं विदधाति। सुवम् इत्येतयोः नपुंसकात् उत्तरयोः लुग् भवति। अर्थात् नपुंसकात् प्रातिपदिकात् विहितयोः सु अम् इत्यनयोः प्रत्यययोः लुग् भवति। यथा दधि तिष्ठति दधि पश्य, मधु तिष्ठति मधु पश्य, त्रपु तिष्ठति त्रपु पश्य, जतु तिष्ठति जतु पश्य इत्यादि। एकं रूपं तावत् तत्र सु प्रत्ययस्य अपरम् अम् प्रत्ययस्य रूपं वर्तते। दधि तिष्ठति इति सुप्रत्ययस्य उदाहरणं, दधि पश्य इति अम् प्रत्ययस्य। एवमेव मधु तिष्ठति मधु पश्य, त्रपु तिष्ठति त्रपु पश्य, जतु तिष्ठति जतु पश्य। अत्र एतेभ्यः सर्वेभ्यः विहितः प्रथमा एकवचने सु इत्यस्य, द्वितीया एकवचने अम् इत्यस्य, अनेन सूत्रेण लुग् भवति। तद ब्राह्मण कुलम् इत्यत्र लुकात् यदाद्यत्वं बाध्यते। तात्पर्यं तद ब्राह्मण कुलम् इति वर्तते। तद ब्राह्मण कुलम् अर्थात् तस्य ब्राह्मणस्य कुलम् इत्येवं रूपेण। अत्र सः ब्राह्मणः स चासो ब्राह्मणः तद्ब्राह्मणस्य कुलम्, अथवा
तच्च ब्राह्मण कुलम इति तद ब्राह्मण कुलम अत्र तदादि नामः इति आत्वम कथम न भवति तो ब्राह्मण कुलम अथवा स्वब्राह्मण कुलम इति स्यात् तदा उच्यते अत्र षड्भ्योर्गिरि सूत्रेण लुक प्रवृत्ति प्रथमं भवति अतएव अत्र लुक जायते अतः तस्य विभक्ति परत्वाभावात् अत्र त्यदादि नाम सूत्रेण अत्वं न भवति चेदित्थम् उच्यते प्रत्ययलोपे प्रत्ययलक्षणेन तत्र सुप्रत्ययम् आदाय अत्र अत्वं भवेत् तन्न वक्तुं शक्यं कथमिति अत्र नलुप्ताङ्गस्य इति निषेधात् प्रत्ययलोपे प्रत्ययलक्षणितस्य प्रवृत्तिर्न भवितुमर्हति अत्र प्रश्नः भवति बाधनं कथं क्रियते परत्वात् नित्यत्वात् अन्तरङ्गत्वात् अबाधत्वात् वा कथं क्रियते तदा उच्यते पूर्वविप्रतिषेधेन नित्याद्वा पूर्वविप्रतिषेधेन पूर्वविच्छेदेन अत्र एतस्य विधानं भवितुमर्हति अथवा नित्यत्वादपि विधानं भवितुमर्हति लोको हि नित्यम् अतोम इति सूत्रं वर्तते लोकः निमित्तं किम् अतोम अतोम इति लक्षणान्तरेण विहन्यते यतो लुकः निमित्तम् अतोम इति लक्षणान्तरेण विहन्यते न पुनः तदाद्यत्वेनैव विहन्यते यस्य च लक्षणान्तरेण निमित्तं तद अनित्यं यस्य लक्षणान्तरेण अन्येन सूत्रेण निमित्तं विहिन्यते तद अनित्यं भवति अत्र लुकः निमित्तम् अतोम इति अन्येन लक्षणेन विहन्यते किन्तु तदादेः निमित्तं न विहन्यते न पुनः तदाद्यत्वेनैव यस्य च लक्षणान्तरेण निमित्तं विहन्यते तत् अनित्यं भवति फलतः अत्र किमस्ति यत् अत्र तदादत्वं लुका बाध्यते नित्यत्वाच्चापि बाध्यते इति तस्य तात्पर्यं वर्तते इत्थम् अत्र काशिकाकारेण एतस्य सूत्रस्य व्याख्यानम् अत्र काशिकाकारेण विहितम् अधुना वयं भाष्यदृष्ट्या एतत् सूत्रे विचारयामः स्वमोर्नपुंसकात् अत्र एतत् सूत्रविषये कात्यायनः कथयति स्वमोर्लुक्त्यदादिभ्यश्च समोर्लुक्त्यदादिभ्यश्चेति वक्तव्यम् त्यदादिभ्यः विहितस्य स्वमोर्लुक् भवति नपुंसकलिङ्गे किमर्थम् इत्थम् उक्तं वर्तते तेन किं भवति किञ्च प्रयोजनम् एतस्य पूर्वम् एतस्य कथनस्य उच्यते ह्यापि यथा स्यात् तद् ब्राह्मणकुलम् इत्यत्र तदानीमिति आत्मस्य प्राप्तिर्भवति लुकः प्राप्तिर्भवति किन्तु अत्र लुक् भवति अत्वं न भवति प्रश्नः जायते किं कारणं पुनः न सिद्ध्यति अर्थात् किं कारणं यत्र अत्वस्य विधानं न भवितुमर्हति अनन्तरं तदा उच्यते कृते ह्यत्वे न लुक् भवेत् अर्थात् एवमपि स्यात् आत्वं स्यात् अनन्तरं लुक् अपि भवेत् तदा उच्यते कृते ह्यत्वे न लुक् भवेत् अत्वे कृते लुक् न भवितुमर्हति इदमि तर्हि इत्थं भवान् कथं वदति तर्हि पूर्वम् इत्थमेव निश्चिनोतु यत् पूर्वम् आत्वं करणीयं वा लुक् वा करणीयम् इदमि सम्प्रधार्यम् आत्वं क्रियतां लुक् इति किमत्र कर्तव्यम् तदा उच्यते परत्वात् आत्वं करणीयम् तदा उच्यते परत्वात् भवान् कथयति अत्र लुक् तु नित्यः कृतेपि अत्वे प्राप्नोति अकृतेपि प्राप्नोति तदा उच्यते लुक् अत्र अनित्यः वर्तते वस्तुतः अनित्यः लुक् न हि कृतेत्वे प्राप्नोति यतो हि यदा अत्वं विधानं भवति तदा तु लुकः प्राप्तिरेव नास्ति कथं प्राप्तिर्नास्ति अतोम इत्यंभावेन भवितव्यम् तत्र अतोम इति सूत्रेण सु अम् इत्यनयोः स्थाने अम् इत्येव आदेशः भवति
तस्मात्यदादिभ्यश्चेति वक्तव्यम्। अर्थात त्यजादिषु विषये अत्र त्यजादि नाम इति सूत्रं प्रवाद्य स्वमोर्नपुंसकाय सूत्रेण लुक् विधानं पूर्वं भवति न तु आत्मम्। अनित्याः लुक् नहि कृतेपि अत्वे प्राप्नुयात् अतोम् इत्यं भावेन भवितव्यम्। अर्थात लुक् तत्र अत्वे कृते अतोम् इति सूत्रेण अम्भावः स्यात्। तस्मात् त्यजादिभ्यश्चेति वक्तव्यम् एवं। अर्थात त्यजादिभ्यः तदादीन उद्दिश्य विहिता ये कार्य विशेषाः तेन भवन्ति। अत्र पुनः अत्र विचार्यते, इदं विचार्यते शी लुंग नुम विधिषु नपुंसक ग्रहणम शब्द ग्रहणम वा स्यात् अर्थ ग्रहणम। अर्थात शी विषय, शी विधान विषय, शी विधान विषय, लुग विषय, नो विधान विषय यत्र नपुंसक शब्दस्य ग्रहणं वर्तते तस्य मुख्यं प्रयोजनं किं वर्तते, किं करोति एतत् सूत्रं। यदा उच्यते नपुंसक ग्रहणं शब्द ग्रहणं वा स्यात् अर्थ ग्रहणं वा, अर्थात नपुंसक शब्दस्य तत्र ग्रहणं करणीयं वा अथवा नपुंसकस्य अर्थस्य अत्र ग्रहणं करणीयं वा इति प्रश्नः अत्र भवति। भाष्यकारः एतद्विषये कथयति कश्चात्र विशेषः भवतु शब्दग्रहणं वा स्यात् अर्थग्रहणं वा स्यात् किम् अत्र वैचित्र्यं। तदा उच्यते शी विधान विषये जस्सो शी इत्यनेन शी विधानं भवति। शी विधानं नपुंसकात् इति सूत्रेण शी विधानं भवति। समूर् नपुंसकात् इति सूत्रेण लुग् विधानं भवति। नपुंसकस्य झलचः इकोचिनं विभक्त इति सूत्रेण नुमागमः भवति। एतेषां विधीनां विधान विषये नपुंसक ग्रहणमत्र करणीयम् इति भवान् वदति। तो तर्हि नपुंसक ग्रहणं शब्द ग्रहणं चेत् अन्य पदार्थे प्रतिषेधः, अन्य पदार्थे प्रतिषेधः स्यात्। यतोहि अन्य पदार्थे अन्यस्य पदार्थस्य बोधकत्वेन चेत् अन्य पदार्थः तत्र पुमान् पुम् तत्र पुल्लिङ्गः शब्दः भवति, तर्हि तत्र प्रवृत्तिरेव न स्यात्। शी लुङ् नो विधिषु नपुंसकग्रहणं शब्दग्रहणं चेत् अन्य पदार्थे प्रतिषेधः बहुत्रपुः बहुत्रपु। एवमेव अत्र किमस्ति भवान् वदति तद्विषये। अत्र बहूनि त्रपूणि यस्य अथवा बहूनि, तो अत्र बहुत्रपूः बहुत्रपू बहुत्रपवः इति प्रयोगः भवति। तो अत्र अन्य पदार्थे विद्यमानः त्रपु शब्दः वर्तते प्रवर्तते, तर्हि अत्रापि विभक्तिर्लुक् स्यात्। इष्यते न भवेत्। बहुत्रपुः बहुत्रपूः बहुत्रपवः इति भवेत्। तर्हि अत्र किं करणीयम् एतद्विषये भाष्यकारः कथयति। तर्हि भवतु न, एतद्विषये वयम् इत्थं चिन्तयामः यत्र नपुंसक अत्र किं भवति, अस्तु तर्हि शब्दग्रहणमेव नहीं एवं तत्र दोषः, तर्हि अस्तु तर्हि अर्थग्रहणं शब्दग्रहणं विषये अत्र एतत् चिन्तनं यत्र दोषः अत्र दत्तः वर्तते। अस्तु तर्हि अर्थग्रहणं क्रियते। यदि अर्थग्रहणं क्रियते तर्हि प्रियसक्तना ब्राह्मणेन इत्यत्र अनं प्राप्नोति। तत्र अत्र किमस्ति, यदार्थग्रहणं क्रियते यदि अर्थग्रहणं प्रियसक्तनः
प्रियाणि सखीनि यस्य ब्राह्मणस्य सः ब्राह्मणः प्रियसख्ता भवति। प्रियसख्ता अत्र एवं अर्थग्रहणं चेत् क्रियते तर्हि सख्तना ब्राह्मणेन इति अनङ् अत्र प्राप्नुयात्। यतोहि अत्र अस्ति तत् सक्षणम् अनङ् उदात्तः हि सूत्रेण अनङ् आदेशस्य प्राप्तिः स्यात् टादि विभक्ति विषये टादि अजादि विभक्ति विषये इति एकः दोषः भवति। प्रियसख्तना ब्राह्मणेन इत्यस्य स्थाने अत्र अनङ् आदेशः प्राप्नोति। अस्तु तर्हि शब्दग्रहणमेव क्रियते नपुंसक शब्दग्रहणमेव ननु चोक्तं शिशि लुङ् नुम् विदूषित नपुंसकग्रहणं शब्दग्रहणं चेत् अन्य पदार्थे प्रतिषेधः करणीयः भवेत् इति भवान् वदति। तत्र दोषस्तु दत्त एव। तदा उच्यते तस्य दोषस्य परिहारः भवति। कीदृशः परिहारः? सिद्धान्तो प्रकृतार्थ विशेषणत्वात् इति वार्तिकम्। सिद्धमेतत् कथं? प्रकृतार्थ विशेषणत्वात्, अर्थात अत्र प्रकृतस्य अर्थस्य विशेषणत्वं वर्तते। प्रकृतस्य अर्थात्र विशेषः भवति। तर्हि प्रश्नः स्वाभाविकः भवति, कथं भूतश्च अर्थः इति विषये प्रश्नः। तदा उच्यते प्रकृतस्य अर्थः विधीयते किंच प्रकृतम् अङ्गम्। अङ्गम् अत्र प्रकृतं वर्तते। अङ्गस्य अवयवस्य शि शी लुङ् नुमः तो एतद् विषये उच्यते यत् किंच प्रकृतम् अङ्गम् अङ्गस्य शिशि लुङ् नुमः भवन्ति नपुंसके वर्तमानस्य। तदा उच्यते अत्र कथं स्यात्? प्रियसख्तना ब्राह्मणेन। अतु प्रियसख्तन शब्दः पुल्लिङ्गे वर्तते न तु नपुंसकलिङ्गे। तदा उच्यते सर्वत्र तु नपुंसक अर्थस्य ग्रहणं, किन्तु अस्त्यादिषु विषये शब्दस्य ग्रहणम्। अस्त्यादिषु शब्दग्रहणम् इति वार्तिककारः वदति। अर्थात अस्त्यादिषु विषये नपुंसकग्रहणम् अत्र शब्दग्रहणं द्रष्टव्यम्। तेन युक्तं पुनरिदं विचारयितुम् एतद् विचारयितुं युक्तम् इति सर्वत्र तत्र एतद् विषये उच्यते युक्तं पुनरिदं विचारयितुं ननु अनेन असंदिग्धेन अर्थग्रहणेन भवितव्यम्। अर्थात असंदिग्धतया अत्र अर्थग्रहणं करणीयम्। नहि नपुंसकं नाम शब्दोऽस्ति। अतः नपुंसकं नाम का न कश्चन शब्दः वर्तते। तो एवं अत्र इत्थं भूतं चिन्तनं कृतं वर्तते। अग्रे अत्रैव विचारः भवति नहि नपुंसकं नाम शब्दोऽस्ति। नहि नपुंसकं नाम शब्दोऽस्ति। एवं उच्यते एतद्विषये यत् नहि नपुंसकं नाम शब्दोऽस्ति। नपुंसके विद्यमान अत्र नाम शब्दः नास्ति। नाम शब्द इत्युक्ते तत्र प्रातिपदिकम् एवं नास्ति इति अत्रापि एतस्य कथनं। तर्हि शिशु शिशि लुङ् एव एतद्विषये क्षम्यतां तत्र नहि नपुंसकं नाम शब्दोऽस्ति। नपुंसकं नाम शब्दो नास्ति। एवं तर्हि उच्यते अस्त्यादिषु शब्दग्रहणम्। अत्रापि अर्थग्रहणम्। अर्थात अस्त्यादिषु तु शब्दग्रहणं भवति, किन्तु अत्र नपुंसक इत्यनेन अर्थग्रहणं वर्तते।
कुत्र अर्थग्रहणं भवति उच्यते तावत् अत्र समूर्णपुंस्कात् इति सूत्रम्। अत्र एतावान् सन्देहः, अत्र सन्देहः अपि कश्चन अत्र टङ्गितः। क्व प्रकृतस्य अर्थः विधीयते, क्व गृह्यमाणस्य, अर्थात् प्रकृतस्य अर्थः क्व गृह्यते, गृह्यमाणस्य अर्थः क्व गृह्यते। तदा उच्यते तत्र एतद्विषये उच्यते यत् शिशि लुङ् नुम् विधिषु प्रकृतस्य अर्थः विशेष्यते। शिशि लुङ् नुम् विधिषु प्रकृतस्य अर्थः माने प्रकरण प्राप्तस्य अर्थस्य उपयोगः भवति। और अस्थ्यादिषु एतद्विषये किं करणीयम्? तदा उच्यते यत् शिशि लुङ् नुम् विधिषु प्रकृतस्य अर्थः विशेष्यते अस्थ्यादिषु गृह्यमाणस्य, अर्थात येषां येषां ग्रहणं क्रियते तस्य तस्य शब्दस्य तथा विवक्षा भवति इत्यर्थः। इत्थम् अनयोः सूत्रयोः व्याख्यानं तत्र कैयटभाष्यकाराभ्यां विहितं वर्तते। एवम् एतस्यापि विषये अत्र चिन्तनं जातम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।